ॐ नमः सर्वसूरिभ्यः उपाध्यायेभ्य ॐ नमः। ॐ नमः सर्वसाधुभ्यः सत्त्वदृष्टिभ्य ॐ नमः। ॐ नमः शुद्धबोधेभ्यश्चारित्रेभ्यो नमो नमः। श्रेयसेस्तु श्रियस्त्वेतादर्हदाद्यष्टकं शुभं स्थानेष्वष्टसुविन्यस्तं पृथग्बीजासमन्वितम्। अद्यं पदं शिरो रक्षेत् परं रक्षतु पालकम्। तृतीयं नयनं रक्षेत् तुर्यं रक्षतु नासिकाम्। पञ्चमं तु मुखं रक्षेत् षष्ठं रक्षतु कण्ठकम्। नाभ्यन्तं सप्तमं रक्षेत् पादान्तां चाष्टमं पुनः।